Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Pratamam Dasakam, that is, glory of the Lord. Pītāmbaram Karavirājita Shankachakra Kaumodaki Sarasijam Karunasamudram Radha Sahayam Atisundara Mandahasam Vātālayesham Anisham Hrudi Bhavayami. Komalam Kūjayan Venum Shāmaloyam Kumarakah Vedavedyam Parabrahma Bhasatam Purato Mama. Sandranandavabodhatmakam anupamitam kaladeshavadibhyam nirmuktam nityamuktam nigamashatasahasrena nirbhasyamanam aspashtam dushtamatre punah uru purushadatmakam brahmatat तत्तावत् भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा भजति बत जनः शुद्रतैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेव आश्रयामः. सत्वं यत्तत् पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैः भूतेन्द्रियैः तेवपुरिति बहुशः श्रूयते व्यासवाक्यं तत्स्वच्छत्वात् यत् अच्छादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्याः रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते. निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्मसिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मात् नो निष्कलस्त्वं सकल इति वचः त्वत्कलास्वेव भूमन्. निर्व्यापारोऽपि निष्कारणम् अजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिः असति कल्पापि कल्पादिकाले
तस्याः संशुद्धमंसं कमपि तम् अतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्कलीलानिलयनम् अमृतस्यन्दसन्दोहम् अन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतरभवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितम् अजितमया नैवम् अद्य अभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं त्वद्वपुः छिद्रसाद्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरेरमेरन् नम्राणां सन्निधत्से सततमपि पुरः तैः अनभ्यर्थितानपि अर्थान् कामान् अजस्रं वितरसि परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यः निरवधिकफलः पारिजातो हरे त्वं शुद्रं तं चक्रवाटीद्रुमम् अभिलषति व्यर्थम् अर्थिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्याद् ईशतेऽन्ये जगति परजने स्वात्मनोऽपि ईश्वरस्त्वं त्वयि उच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्वीतभाग्याः त्वं च आत्मा राम एवेति अतुलगुणगणाधार सौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशः निःस्पृहैश्चोपगीतम् अङ्गासङ्गाः सदा श्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता तत्त्वातागारवासिन् मुरहर भगवच्चब्दमुख्याश्रयोऽसि ॐ तत्सदिति श्रीमन्नारायणीये प्रथमं दशकं समाप्तम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष श्रीकृष्ण।
Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.